नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। चलनचित्रप्रकाशनवेलायामेव चित्रस्य व्याजचित्रदर्शने न्यायनिर्देशं दृढीकर्तुं फिल्म प्रोड्यूसर्स् असोसिएशन विभागः चित्रसम्बन्धि व्याजचित्रप्रकाशनं परिशोधितुम् एथिकल हैकर्स जनेभ्यः दायित्वं दत्तमस्ति। अधिकृतपक्षात् व्याजप्रसारकेभ्यः न्यायबन्धनाय व्यवस्थां कल्पयित्वा प्रोड्यूसर्स् असोसिएशन विभागः केरले अनधिकृतरीत्या कार्यकरणम् उद्दिश्य आगतवतात् अधिकाः अपि अनधिकृत बेङ्ग्लादेशी जनाः एव। तेषाम् आतङ्कबन्धं सन्ति इत्यपि सूचना अधिकृतेभ्यः प्राप्तमस्ति। किन्तु केन्द्र अधिकृतानां प्राक्सूचनां विहाय एव अत्रत्य प्रशासनपक्षः आरक्षकपक्षात् अपि विषयेऽस्मिन् अलम्भावः दृश्यते। IPL मध्ये अद्य चेन्नई बेंगलुरु प्रतियोगिता 5 विकेट् निमित्तं हैदराबादम् अतिक्रम्य लक्नौ। वार्ताः विस्तरेण। अमेरिकायां पठनाय आगतछात्रेषु ये राष्ट्रविरुद्धकार्यं निमित्तं प्रतिषेधकार्याय गमिष्यन्ति तेभ्यः राष्ट्रप्रवेशन अनुमतिपत्रं निराकरिष्यन्ति इति प्राक्सूचनां दत्त्वा US स्टेट् सेक्रेटरी मार्को रूबियो अमेरिकायां राष्ट्रविरुद्धकार्याय गत 300 छात्राणां प्रवेशनानुमतिपत्रं निषिद्धवन्तः अधिकृताः। छात्राणां दायित्वं पठनमेव राष्ट्रविरुद्धता नैव इति ज्ञातव्यं मार्को रूबियो अवदत्। अमेरिकायां सन्ति राष्ट्रे एवं आगम्यमानेभ्यः छात्रेभ्यः गौरवयुक्तं सूचनां ददाति मार्को रूबियो। विदेशराष्ट्रेभ्यः छात्राः केवलं पठनाय अमेरिकायां विद्यमान सर्वकलाशालां प्रति आगच्छन्ति। अक्रमप्रवर्तनं कर्तुं तद्वत् ग्रन्थशालानां नाशाय अथवा सहपाठिछात्राणाम् अपघातं कर्तुं वा नास्ति इति सः अवोचत्। यः कोऽपि एवं करोति तर्हि तेषां विसा अनुमति तिरस्कृत्य तेषां प्रतिगमनं भविष्यति इत्यपि सः अवोचत्। Anywhere in the world, let me just send this message out. If you apply for a visa to enter the United States and be a student, and you tell us that the reason why you're coming to the United States is not just because you want to write op-eds, but because you want to participate in movements that are involved in doing things like vandalizing universities, harassing students, taking over buildings, creating a ruckus, we're not going to give you a visa. If you lie to us and get a visa and then enter the United States and with that visa participate in that sort of activity, we're going to take away your visa. And once you've lost your visa, you're no longer legally in the United States, and we have a right, like every country in the world has a right, to remove you from our country. So it's just that simple. I think it's crazy. I think it's stupid for any country in the world to welcome people into their country that are going to go to your universities as visitors. They're visitors. And say, I'm going to your universities to start a riot. I'm going to your universities to take over a library and harass people. I don't care what movement you're involved in. विसा अनुमति तिरस्कृताः अमेरिकायां वासं कर्तुं न शक्नुवन्ति। तस्मात् तादृशान् जनान् इमिग्रेशन् कस्टम्स् एन्फोर्स्मेण्ट् विभागात् एतेषां प्रतिगमनं साध्यं करिष्यति इत्यपि US स्टेट् सेक्रेटरी विज्ञापयत्। अनेन कारणेन 300-अधिकानां छात्राणां विसा अनुमति एतादृशरीत्या तिरस्कृतमस्ति इति मार्को रूबियो अवोचत्। देशविरुद्धप्रवर्तनेषु व्यापृतानां छात्राणाम् उपरि कर्शनप्रक्रमः स्वीकरणीयः इति सर्वकलाशालां प्रति ट्रम्प निर्देशं दत्तवान् आसीत्। वार्तादलं जनम्। अमेरिका राष्ट्रेण साकं मित्रता पूर्णरीत्या समापितमस्ति इति केनडा राष्ट्रस्य प्रधानमन्त्री मार्क कार्नी व्यक्तीकरोत्। सेना सुरक्षा विभागे प्रवर्तमान सहकारी भावमपि समापितमस्ति। एप्रिल् मासस्य 28 दिनाङ्के आगम्यमान निर्वाचन प्रतियोगितां ज्ञात्वा एव राजनैतिकरीत्या मार्क कार्नेः सूचनांशः। अग्रिममासे भविष्यमाण कानडादेशस्थ निर्वाचने अमेरिका विरुद्ध चिन्ताम् आनयति मार्क कार्नी। क्याबिनेट् मेलनात् पूर्वं मार्क कार्नी स्वीयनिर्णयं व्यक्तं कृतवान् अस्ति। अमेरिकया साकं बहुकालेभ्यः प्रवर्तमानबन्धं समाप्तमित्यपि कानडादेशस्थ प्रधानमन्त्री अवोचत्। सैनिक-साമ്പത്തികरङ्गे विद्यमानबन्धः सैनिकसुरक्षास्थाने विद्यमानसहकरणं च समाप्तमस्ति। कानडादेशस्य साമ്പത്തികरङ्गं पुनराविष्करणीय इति कश्चन अवसरः सम्प्राप्तः अस्ति इत्यपि मार्क कार्नी अवोचत्। Our biggest challenge as a country is becoming the most urgent. Over the coming weeks, months and years, we must fundamentally reimagine our economy. We will need to ensure that Canada can succeed in a drastically different world.
The old relationship we had with the United States, based on deepening integration of our economies and tight security and military cooperations, is over. What exactly the United States does next is unclear. But what is clear is that we, as Canadians, have agency. कार्यानस्य तद्वत् यानस्य सामग्रिभ्यः निकुतिविषये विद्यमान अमेरिकायाः निर्णयं कानडादेशाय साമ്പत्तिकरङ्गे बाध्यतां जनयति। बृहत्तम साമ്പत्तिकप्रतिसन्धितः कानडायाः साമ്പत्तिकव्यवस्था पुनर्निर्माणं करिष्यति इति सः अवोचत्। लिबरल् पार्टी दलस्य नेता मार्क् कार्नी इत्यस्य निर्वाचनप्रचारणं शक्तं कृते साहचर्ये निर्णायकप्रख्यापनमिदं श्रद्धेयं भवति। वार्तादलं जनम्। जम्मूकश्मीरस्थ कत्वास्थाने सेनाक्रमः सीमाप्रान्तान् उल्लङ्घ्य आगत आतङ्कवादत्रयं सेनाविभागः मारितमस्ति। 4 सुरक्षाकर्मकरेभ्यः वीरमृत्युः। परिशोधना अधुनापि अनुवर्तते। जम्मूकश्मीरस्थ कत्वस्थाने शक्तियुक्तरीत्या आतङ्कवादजनैः साकं रक्षिभटानां सङ्घटनं सञ्जातमस्ति। आपद्घटनायां रॉकेट् लॉन्चर् उपाधिना साकं नवीनयुद्धवस्तूनि उपयुक्तवन्तः इत्येव सूचना प्राप्ता आसीत्। कत्वस्थसैन्यान् वनमेखलायां होरापरिधौ प्रवृत्त आक्रमणात् परम् आतङ्कवादीन् मारितवन्तः रक्षिभटाः। जैशे मोहम्मद आतङ्कवादीनाम् आक्रमणमेव सञ्जातमस्ति। अधुनापि आतङ्कचतुष्कं वनप्रान्तौ सन्ति इत्येव एतदनु सूचना। कत्वास्थानस्य नियन्त्रणरेखास्थाने यानमुपयुज्य युद्धवस्तूनि साकम् आतङ्कवादयः आगतः इति प्राक् सूचना सेनाविभागाय प्राप्तमासीत्। अतः सेना 5 दिनकालपरिधौ परिशोधनायाम् आसीत्। समये एव कश्मीरस्थ 4 कर्मकराः वीरमृत्युं प्राप्तवन्तः। एक DYSP वर्येण साकं रक्षिभटत्रयं चिकित्सायां भवन्ति। वार्तादलं जनम्। अरविंद केजरीवालं विरुद्ध्य पुनः अपि न्यायविचारणा पञ्जीकृतमस्ति। प्रशासनकाले अनुवदित सार्वकारीयधनं दुरुपयोगं कृतमस्ति इति ज्ञात्वा एव न्यायविचारणा पञ्जीकृता। देहली रक्षिपुरुषाः एव FIR पञ्जीकृतवन्तः। 19-द्विसहस्रतमकाले समर्पित परिदेवनम् अनुसृत्य भवति न्यायविचारणा। पश्चिमबंगाल मध्ये हैन्दव संस्थाः यानानि च नाशयित्वा तीव्र इस्लामिक पक्षात् आक्रमः। वीधिमध्ये विद्यमान सर्ववस्तूनि ते नाशितवन्तः। केन्द्रसायुधसेनाङ्गान् विन्यसनीयमिति उक्त्वा विपक्षदलनेता गवर्नर CV आनन्दबोसाय परिदेवनं समर्पितमस्ति। माल्डा जनपदस्थ मोत्तबारी मेखलायां प्रकोपनं विना आसीत् आक्रमः। हैन्दवानां वंशहत्या एव तत्र प्रचलति इति विपक्षदलनेता सुवेन्दु अधिकारी व्यक्तयति स्म। अक्रमदृश्यानि सामाजिकमाध्यमे अधुनापि प्रचलितमस्ति। म्यान्मार् प्रविश्यायां भूचलनं रेखितमस्ति। 7.7 इति सूचितमस्ति। शक्तिरीत्या अनुबन्धचलनमपि प्राप्तमस्ति। मोनिवा नगरीतः 50 किलोमीटर् परिधौ प्राचीस्थाने विद्यमान मध्य म्यान्मार् आसीत् भूप्रकम्पस्य प्रभवकेन्द्रम्। आपत्स्थानात् सुरक्षितस्थानं प्रति सामान्यजनान् निवारितवन्तः। उन्मादक औषधीनां प्रयोगं कुर्वतेभ्यः HIV रुग्णता प्रसारिता इति सूचना। रुग्णबाधा सम्बन्धी परिशोधना अपि अपजये एव। इतरकर्मकराः अपि समयानुसारं परिशोधनानिमित्तं न गच्छन्ति स्वास्थ्यपक्षात् सूचितमस्ति। मलप्पुरं जनपदस्थ वळाञ्जेरी नगरे केवलं 10 अधिकेभ्यः एव मासद्वयपरिधौ रुग्णबाधा स्थिरीकृताः। देहलीस्थ शीर्षन्यायाधिपस्य जस्टिस् यशवन्त वर्मा इत्यस्य गृहात् अनधिकृतरीत्या धनं प्राप्तविषये प्रत्यावेदनपत्रिका प्राप्ता। विषयेऽस्मिन् अङ्गसमितित्रयस्य प्रमाणांशमेव प्राप्तमस्ति। चीफ् जस्टिस् वर्यस्य परिशोधनायाः पश्चात् न्यायनिर्देशं स्वीकरिष्यति इति सर्वोच्चन्यायालयात् सूचितमस्ति। जस्टिस् यशवन्त वर्मां विरुध्य FIR पञ्जीकरणीयमिति आवश्यम् उन्नीय मलयाळी न्यायवादी मैथ्यूस् J. नेडुम्बारा हर्जिपत्रं समर्पितमासीत्। विषयेऽस्मिन् भवति सर्वोच्चन्यायालयस्य निर्धारणा। वार्ता संस्कृतमत्र सम्बध्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।